श्रीगणपत्यथर्वशीर्षं हरिः ओं। नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं, ऋतं वच्मि सत्यं वच्मि। अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः, त्वमानन्दमयस्त्वं ब्रह्ममयः, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते, सर्वं जगदिदं त्वत्तत्तिष्ठति, सर्वं जगदिदं त्वयि लयमेष्यति, सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो निलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वमवस्थात्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः। त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरों। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम्। एतत्तव मनुष्वरूपं गकारः पूर्वरूपम्, अकारो मध्यमरूपम्, अनुस्वारश्चान्त्यरूपं, बिन्दुरुत्तररूपं, नादः सन्धानं, संहिता सन्धिः। सैषा गणेशविद्या गणकऋषिः निचृद्गायत्री छन्दः। गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं, रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं, रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं, रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं, भक्तानुकम्पिनं देवं जगत्कारणमच्युतम्। आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम्। एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये। नमस्ते अस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। फलश्रुतिः एतदथर्वशीर्षं योधीते स ब्रह्मभूयाय कल्पते, स सर्वतः सुखमेधते, स सर्वविघ्नैर्न बाध्यते, स पञ्चमहापापात् प्रमुच्यते। सायमधीयानो दिवसकृतं पापं नाशयति, प्रातर्धीयानो रात्रिकृतं पापं नाशयति, सायं प्रातः प्रयुञ्जानो अपापो भवति, सर्वत्राधीयानोपविघ्नो भवति, धर्मार्थकाममोक्षं च विन्दति। इदम् अथर्वशीर्षमशिष्याय न देयं, यो यदि मोहाद्दास्यति स पापीयान् भवति। सहस्रावर्तनात् यं यं काममधीते तं तमनेन साधयेत्। अनेन गणपतिभिषिञ्चति स वाग्मी भवति, चतुर्थ्यामस्नं जपति स विद्यावान् भवति, स यशोवान् भवति। इत्यथर्वणवाक्यं। ब्रह्माद्यावरणं विद्यात् न बिभेति कदाचनेति, यो दूर्वाङ्कुरैर्यजति स वै श्रवणोपमो भवति।
यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति। यो मोदकसहस्रेण जयति स वाञ्छितफलमवाप्नोति। यः साज्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् साम्यग्राहीत्वा सूर्यवर्चस्वी भवति। सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते। स सर्वविद्भवति स सर्वविद्भवति। य एवं वेद इत्युपनिषत्। शान्तिमन्त्रः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। श्रीगणेशदुर्गैस्तोत्रम्। श्रीकृष्ण उवाच। वद शिवमहानाथ पार्वतीरमणेश्वर दैत्यसङ्ग्रामवेलायां स्मरणीयं किमीश्वर। ईश्वर उवाच। शृणुकृष्ण प्रवक्ष्यामि गुह्याद्गुह्यतरं महत्। गणेशदुर्गदिव्यञ्च शृणु वक्ष्यामि भक्तितः। त्रिपुरवधवेलायां स्मरणीयं कमीश्वर। दिव्यदुर्गप्रसादेन त्रिपुराणां वधः कृतः। श्रीकृष्ण उवाच। हेरम्बस्य दुर्गमिदं वदत्वं भक्तवत्सल। ईश्वर उवाच। शृणुवत्स प्रवक्ष्यामि दुर्गं वैनायकं शुभं। संग्रामे च श्मशाने च अरण्ये चोरसङ्कटे नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात्। प्राच्यां रक्षतु हेरम्बः आग्नेयामग्नितेजसा। यां यां लम्बोदरो रक्षेत् नैऋत्यां पार्वतीसुतः। प्रतीच्यां वक्रतुण्डश्च वायव्यां वरदप्रभुः। गणेशः पातु औदिच्याम् ईशान्यामीश्वरस्तथा। ऊर्ध्वं रक्षेद्धूम्रवर्णो ह्यधस्तात्पापनाशनः। एवं 10 दिशो रक्षेत् हेरम्बो विघ्ननाशनः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठेन्नरः कोटिजन्मकृतं पापम् एकावृत्तेन नश्यति। गणेशाङ्गारशेषेण दिव्यदुर्गेण मन्त्रितं ललाटं चर्चितं येन त्रैलोक्यवशमानयेत्। मात्रागमसहस्राणि सुरापानशतानि च तत्क्षणात्तानि नश्यन्ति गणेशतीर्थवन्दनात्। नैवेद्यं वक्रतुण्डस्य नरो भुङ्क्ते तु भक्तितः। राज्यदानसहस्राणि तेषां फलमवापुनुयात्। कदाचित् पठ्यते भक्त्या हेरम्बस्य प्रसादतः। शाकनीडाकनीभूतप्रेतवेतालराक्षसाः ब्रह्मराक्षसकूष्माण्डाः प्रणश्यन्ति च दूरतः। भूर्जे वा ताडपत्रे वा दुर्गं हेरम्बमालिखेत्। करमूले धृतं येन करस्थाः सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथिव्यदानि शतानि च। गजदानसहस्रं च गणेशस्तवनात् फलम्। गजदानसहस्रं च गणेशस्तवनात् फलम्। गणेश दिव्य दुर्ग स्तोत्रम संपूर्णम। इसी प्रकार के वीडियो देखने के लिए चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। मिलते हैं अगले वीडियो में। हर हर महादेव। श्री गणपति मंगलमालिका स्तोत्रम। श्रीकंठ प्रेमपुत्राय गौरी वामांगवासिने द्वात्रिंशद्रूपयुक्ताय श्रीगणेशाय मंगलम्। आदिपूज्याय देवाय दन्तमोदकधारिणे वल्लभाप्राणकान्ताय श्रीगणेशाय मंगलम्। लंबोदराय शान्ताय चन्द्रगर्वापहारिणे गजाननाय प्रभवे श्रीगणेशाय मंगलम्। पंचहस्ताय वन्द्याय पाशाङ्कुशधराय च श्रीमते गजकर्णाय श्रीगणेशाय मंगलम्।
द्वैमातुराय बालाय हेरम्बाय महात्मने विकटायाखुवाहाय श्रीगणेशाय मङ्गलम् प्रश्निशृङ्गायाजिताय क्षिप्राभीष्टार्थदायिने सिद्धिबुद्धिप्रमोदाय श्रीगणेशाय मङ्गलम् विलम्बियज्ञसूत्राय सर्वविघ्ननिवारिणे दूर्वादलसुपूज्याय श्रीगणेशाय मङ्गलम् महाकायाय भीमाय महासेनाग्रजन्मने त्रिपुरारीवरोधात्रे श्रीगणेशाय मङ्गलम् सिन्दूररम्यवर्णाय नागबद्धोदराय च आमोदाय प्रमोदाय श्रीगणेशाय मङ्गलम् विघ्नकर्त्रे दुर्मुखाय विघ्नहर्त्रे शिवात्मने सुमुखायैकदन्ताय श्रीगणेशाय मङ्गलम् समस्तगणनाथाय विष्णवे धूमकेतवे त्रयक्षाय भालचन्द्राय श्रीगणेशाय मङ्गलम् चतुर्थीशाय मान्याय सर्वविद्याप्रदायिने वक्रतुण्डाय कुब्जाय श्रीगणेशाय मङ्गलम् तुण्डिने कपिलाक्षाय श्रेष्ठाय ऋणहारिणे उद्दण्डोद्दण्डरूपाय श्रीगणेशाय मङ्गलम् कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने विनायकाय विभवे श्रीगणेशाय मङ्गलम् सच्चिदानन्दरूपाय निर्गुणाय गुणात्मने वटवे लोकगुरवे श्रीगणेशाय मङ्गलम् श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च श्रीराजराजसेव्याय श्रीगणेशाय मङ्गलम् श्रीचामुण्डाकृपापात्र श्रीकृष्णेन्द्रविनिर्मितां विभूतिमातृकारम्यां कल्याण्यैश्वर्यदायिनीं श्रीमहागणनाथस्य शुभां मङ्गलमालिकां यः पठेत् सततं वाणीं लक्ष्मीं सिद्धिमवाप्नुयात् यः पठेत् सततं वाणीं लक्ष्मीं सिद्धिमवाप्नुयात् श्रीगणपतिमङ्गलमालिका स्तोत्रं सम्पूर्णम् श्रीगणपत्यथर्वशीर्षं हरिः ओं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात् अवोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरों गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तव मनुष्यरूपम्
गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निचृद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। फलश्रुतिः एतदथर्वशीर्षं योधीते स ब्रह्मभूयाय कल्पते स सर्वतः सुखमेधते स सर्वविघ्नैर्न बाध्यते स पञ्चमहापापात् प्रमुच्यते। सायमधीयानो दिवसकृतं पापमनाशयति प्रातर्धीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्राधीयानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति। इदम् अथर्वशीर्षमशिष्याय न देयं यो यदि मोहाद्दास्यति स पापीयान् भवति। सहस्रावर्तनात् यं यं काममधीते तं तमनेन साधयेत् अनेन गणपतिभिषिञ्चति स वाग्मी भवति। चतुर्थ्यामस्नं जपति स विद्यावान् भवति स यशोवान् भवति इत्यथर्वणवाक्यं। ब्रह्माद्यावरणं विद्यात् न बिभेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण जयति स वाञ्छितफलमवाप्नोति यः साज्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् साम्यग्राहीत्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद्भवति स सर्वविद्भवति य एवं वेद इत्युपनिषत्। शान्तिमन्त्रः ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। श्रीगणेशदुर्गैस्तोत्रं श्रीकृष्ण उवाच वद शिवमहानाथ पार्वतीरमणेश्वर दैत्यसङ्ग्रामवेलायां स्मरणीयं किमीश्वर। ईश्वर उवाच शृणु कृष्ण प्रवक्ष्यामि गुह्याद्गुह्यतरं महत् गणेशदुर्गदिव्यं च शृणु वक्ष्यामि भक्तितः त्रिपुरवधवेलायां स्मरणीयं कमीश्वर। दिव्यदुर्गप्रसादेन त्रिपुराणां वधः कृतः। श्रीकृष्ण उवाच हेरम्बस्य दुर्गमिदं वदत्वं भक्तवत्सल। ईश्वर उवाच शृण्वत्स प्रवक्ष्यामि दुर्गं वैनायकं शुभं संग्रामे च श्मशाने च अरण्ये चोरसङ्कटे नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात् प्राच्यां रक्षतु हेरम्बः आग्नेयामग्नितेजसा यां यां लम्बोदरो रक्षेत् नैऋत्यां पार्वतीसुतः प्रतीच्यां वक्रतुण्डश्च वायव्यां वरदप्रभुः
गणेशः पातु औदिच्याम् ईशान्यामीश्वरस्तथा ऊर्ध्वं रक्षेद्धूम्रवर्णो ह्यधस्तात्पापनाशनः एवं 10 दिशो रक्षेत् हेरम्बो विघ्ननाशनः हेरम्बस्य दुर्गमिदं त्रिकालं यः पठेन्नरः कोटिजन्मकृतं पापम् एकावृत्तेन नश्यति। गणेशाङ्गारशेषेण दिव्यदुर्गेण मन्त्रितं ललाटं चर्चितं येन त्रैलोक्यवशमानयेत् मात्रागमसहस्राणि सुरापानशतानि च तत्क्षणात्तानि नश्यन्ति गणेशतीर्थवन्दनात् नैवेद्यं वक्रतुण्डस्य नरो भुङ्क्ते तु भक्तितः राज्यदानसहस्राणि तेषां फलमवाप्नुयात् कदाचित् पठ्यते भक्त्या हेरम्बस्य प्रसादतः शाकनी डाकनी भूतप्रेतवेतालराक्षसाः ब्रह्मराक्षसकूष्माण्डाः प्रणश्यन्ति च दूरतः भूर्जे वा ताडपत्रे वा दुर्गं हेरम्बमालिखेत् करमूले धृतं येन करस्थाः सर्वसिद्धयः एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथिव्यदानि शतानि च गजदानसहस्रं च गणेशस्तवनात् फलम् गजदानसहस्रं च गणेशस्तवनात् फलम्। गणेशदिव्यदुर्गस्तोत्रम संपूर्णम। इसी प्रकार के वीडियो देखने के लिए चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। मिलते हैं अगले वीडियो में। हर हर महादेव। श्री गणपति मंगलमालिका स्तोत्रम। श्रीकंठ प्रेमपुत्राय गौरी वामांगवासिने द्वात्रिंशद्रूपयुक्ताय श्रीगणेशाय मंगलम्। आदिपूज्याय देवाय दन्तमोदकधारिणे वल्लभाप्राणकान्ताय श्रीगणेशाय मंगलम्। लंबोदराय शान्ताय चन्द्रगर्वापहारिणे गजाननाय प्रभवे श्रीगणेशाय मंगलम्। पंचहस्ताय वन्द्याय पाशाङ्कुशधराय च श्रीमते गजकर्णाय श्रीगणेशाय मंगलम्। द्वैमातुराय बालाय हेरम्बाय महात्मने विकटायाखुवाहाय श्रीगणेशाय मंगलम्। प्रश्निशृङ्गायाजिताय क्षिप्राभीष्टार्थदायिने सिद्धिबुद्धिप्रमोदाय श्रीगणेशाय मंगलम्। विलम्बियज्ञसूत्राय सर्वविघ्ननिवारिणे दूर्वादलसुपूज्याय श्रीगणेशाय मंगलम्। महाकायाय भीमाय महासेनाग्रजन्मने त्रिपुरारीवरोधात्रे श्रीगणेशाय मंगलम्। सिन्दूररम्यवर्णाय नागबद्धोदराय च आमोदाय प्रमोदाय श्रीगणेशाय मंगलम्। विघ्नकर्त्रे दुर्मुखाय विघ्नहर्त्रे शिवात्मने सुमुखायैकदन्ताय श्रीगणेशाय मंगलम्। समस्तगणनाथाय विष्णवे धूमकेतवे त्रयक्षाय भालचन्द्राय श्रीगणेशाय मंगलम्। चतुर्थीशाय मान्याय सर्वविद्याप्रदायिने वक्रतुण्डाय कुब्जाय श्रीगणेशाय मंगलम्। तुण्डिने कपिलाक्षाय श्रेष्ठाय ऋणहारिणे उद्दण्डोद्दण्डरूपाय श्रीगणेशाय मंगलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने विनायकाय विभवे श्रीगणेशाय मंगलम्। सच्चिदानन्दरूपाय निर्गुणाय गुणात्मने वटवे लोकगुरवे श्रीगणेशाय मंगलम्। श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च श्रीराजराजसेव्याय श्रीगणेशाय मंगलम्। श्रीचामुण्डाकृपापात्र श्रीकृष्णेन्द्रविनिर्मितां विभूतिमातृकारम्यां कल्याण्यैश्वर्यदायिनीं श्रीमहागणनाथस्य शुभां मंगलमालिकां
यः पठेत् सततं वाणीं लक्ष्मीं सिद्धिमवाप्नुयात्। यः पठेत् सततं वाणीं लक्ष्मीं सिद्धिमवाप्नुयात्। श्रीगणपतिमङ्गलमालिका स्तोत्रं सम्पूर्णम्। श्रीगणपत्यथर्वशीर्षं। हरिः ओं। नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि। त्वमेव केवलं कर्तासि। त्वमेव केवलं धर्तासि। त्वमेव केवलं हर्तासि। त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि सत्यं वच्मि। अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात अवोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात। सर्वतो मां पाहि पाहि समन्तात। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः। त्वं सच्चिदानन्दाद्वितीयोऽसि। त्वं प्रत्यक्षं ब्रह्मासि। त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते। सर्वं जगदिदं त्वत्तत्तिष्ठति। सर्वं जगदिदं त्वयि लयमेष्यति। सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो निलो नभः। त्वं चत्वारि वाक्पदानि। त्वं गुणत्रयातीतः। त्वमवस्थात्रयातीतः। त्वं देहत्रयातीतः। त्वं कालत्रयातीतः। त्वं मूलाधारस्थितोऽसि नित्यं। त्वं शक्तित्रयात्मकः। त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरों। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम्। एतत्तव मनुष्वरूपं। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता सन्धिः। सैषा गणेशविद्या गणकऋषिः निचृद्गायत्री छन्दः। गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं। रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं। रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं। भक्तानुकम्पिनं देवं जगत्कारणमच्युतम्। आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम्। एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये। नमस्ते अस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। फलश्रुतिः एतदथर्वशीर्षं योधीते स ब्रह्मभूयाय कल्पते। स सर्वतः सुखमेधते। स सर्वविघ्नैर्न बाध्यते। स पञ्चमहापापात् प्रमुच्यते। सायमधीयानो दिवसकृतं पापमनाशयति। प्रातर्धीयानो रात्रिकृतं पापं नाशयति। सायं प्रातः प्रयुञ्जानो अपापो भवति। सर्वत्राधीयानोपविघ्नो भवति। धर्मार्थकाममोक्षं च विन्दति। इदम् अथर्वशीर्षमशिष्याय न देयं। यो यदि मोहाद्दास्यति स पापीयान् भवति। सहस्रावर्तनात् यं यं काममधीते तं तमनेन साधयेत्। अनेन गणपतिभिः सिञ्चति स वाग्मी भवति।
चतुर्थ्यामस्नं जपति स विद्यावान् भवति स यशोवान् भवति इत्यथर्वणवाक्यं। ब्रह्माद्यावरणं विद्यात् न बिभेति कदाचनेति। यो दूर्वाङ्कुरैर्यजति स वै श्रवणोपमो भवति। यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति। यो मोदकसहस्रेण जयति स वाञ्छितफलमवाप्नोति। यः साज्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् साम्यग्राहीत्वा सूर्यवर्चस्वी भवति। सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते। स सर्वविद्भवति स सर्वविद्भवति य एवं वेद इत्युपनिषत्। शान्तिमन्त्रः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। श्रीगणेशदुर्गैस्तोत्रम्। श्रीकृष्ण उवाच। वद शिवमहानाथ पार्वतीरमणेश्वर दैत्यसङ्ग्रामवेलायां स्मरणीयं किमीश्वर। ईश्वर उवाच। शृणुकृष्ण प्रवक्ष्यामि गुह्याद्गुह्यतरं महत्। गणेशदुर्गदिव्यञ्च शृणु वक्ष्यामि भक्तितः। त्रिपुरवधवेलायां स्मरणीयं कमीश्वर। दिव्यदुर्गप्रसादेन त्रिपुराणां वधः कृतः। श्रीकृष्ण उवाच। हेरम्बस्य दुर्गमिदं वदत्वं भक्तवत्सल। ईश्वर उवाच। शृण्वत्स प्रवक्ष्यामि दुर्गं वैनायकं शुभं। संग्रामे च श्मशाने च अरण्ये चोरसङ्कटे। नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात्। प्राच्यां रक्षतु हेरम्बः आग्नेयामग्नितेजसा। यां यां लम्बोदरो रक्षेत् नैऋत्यां पार्वतीसुतः। प्रतीच्यां वक्रतुण्डश्च वायव्यां वरदप्रभुः। गणेशः पातु औदिच्याम् ईशान्यामीश्वरस्तथा। ऊर्ध्वं रक्षेद्धूम्रवर्णो ह्यधस्तात्पापनाशनः। एवं 10 दिशो रक्षेत् हेरम्बो विघ्ननाशनः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठेन्नरः कोटिजन्मकृतं पापम् एकावृत्तेन नश्यति। गणेशाङ्गारशेषेण दिव्यदुर्गेण मन्त्रितं ललाटं चर्चितं येन त्रैलोक्यवशमानयेत्। मात्रागमसहस्राणि सुरापानशतानि च तत्क्षणात्तानि नश्यन्ति गणेशतीर्थवन्दनात्। नैवेद्यं वक्रतुण्डस्य नरो भुङ्क्ते तु भक्तितः। राज्यदानसहस्राणि तेषां फलमवाप्नुयात्। कदाचित् पठ्यते भक्त्या हेरम्बस्य प्रसादतः। शाकनी डाकनी भूतप्रेतवेतालराक्षसाः ब्रह्मराक्षसकूष्माण्डाः प्रणश्यन्ति च दूरतः। भूर्जे वा ताडपत्रे वा दुर्गं हेरम्बमालिखेत्। करमूले धृतं येन करस्थाः सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथिव्यदानि शतानि च। गजदानसहस्रं च गणेशस्तवनात् फलम्। गजदानसहस्रं च गणेशस्तवनात् फलम्। गणेश दिव्य दुर्ग स्तोत्रम संपूर्णम। इसी प्रकार के वीडियो देखने के लिए चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। मिलते हैं अगले वीडियो में। हर हर महादेव। श्री गणपति मंगलमालिका स्तोत्रम। श्रीकंठ प्रेम पुत्राय गौरी वामांगवासिने द्वात्रिंशद्रूपयुक्ताय श्रीगणेशाय मंगलम्। आदिपूज्याय देवाय दन्तमोदकधारिणे वल्लभाप्राणकान्ताय श्रीगणेशाय मंगलम्। लंबोदराय शान्ताय चन्द्रगर्वापहारिणे
गजाननाय प्रभवे श्रीगणेशाय मङ्गलम्। पञ्चहस्ताय वन्द्याय पाशाङ्कुशधराय च श्रीमते गजकर्णाय श्रीगणेशाय मङ्गलम्। द्वैमातुराय बालाय हेरम्बाय महात्मने विकटायाखुवाहाय श्रीगणेशाय मङ्गलम्। प्रश्निशृङ्गायाजिताय क्षिप्राभीष्टार्थदायिने सिद्धिबुद्धिप्रमोदाय श्रीगणेशाय मङ्गलम्। विलम्बियज्ञसूत्राय सर्वविघ्ननिवारिणे दूर्वादलसुपूज्याय श्रीगणेशाय मङ्गलम्। महाकायाय भीमाय महासेनाग्रजन्मने त्रिपुरारीवरोधात्रे श्रीगणेशाय मङ्गलम्। सिन्दूररम्यवर्णाय नागबद्धोदराय च आमोदाय प्रमोदाय श्रीगणेशाय मङ्गलम्। विघ्नकर्त्रे दुर्मुखाय विघ्नहर्त्रे शिवात्मने सुमुखायैकदन्ताय श्रीगणेशाय मङ्गलम्। समस्तगणनाथाय विष्णवे धूमकेतवे त्रयक्षाय भालचन्द्राय श्रीगणेशाय मङ्गलम्। चतुर्थीशाय मान्याय सर्वविद्याप्रदायिने वक्रतुण्डाय कुब्जाय श्रीगणेशाय मङ्गलम्। तुण्डिने कपिलाक्षाय श्रेष्ठाय ऋणहारिणे उद्दण्डोद्दण्डरूपाय श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने विनायकाय विभवे श्रीगणेशाय मङ्गलम्। सच्चिदानन्दरूपाय निर्गुणाय गुणात्मने वटवे लोकगुरवे श्रीगणेशाय मङ्गलम्। श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च श्रीराजराजसेव्याय श्रीगणेशाय मङ्गलम्। श्रीचामुण्डाकृपापात्र श्रीकृष्णेन्द्रविनिर्मितां विभूतिमातृकारम्यां कल्याण्यैश्वर्यदायिनीं श्रीमहागणनाथस्य शुभां मङ्गलमालिकां यः पठेत् सततं वाणीं लक्ष्मीं सिद्धिमवाप्नुयात्। यः पठेत् सततं वाणीं लक्ष्मीं सिद्धिमवाप्नुयात्। श्रीगणपतिमङ्गलमालिका स्तोत्रं सम्पूर्णम्। श्रीगणपत्यथर्वशीर्षं हरिः ओम्। नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात् अवोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं
त्वं ब्रह्मभूर्भुवः स्वरों गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तव मनुष्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निचृद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। फलश्रुतिः एतदथर्वशीर्षं योधीते स ब्रह्मभूयाय कल्पते स सर्वतः सुखमेधते स सर्वविघ्नैर्न बाध्यते स पञ्चमहापापात् प्रमुच्यते। सायमधीयानो दिवसकृतं पापमनाशयति प्रातरधीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्राधीयानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति। इदम् अथर्वशीर्षमशिष्याय न देयं यो यदि मोहाद्दास्यति स पापीयान् भवति। सहस्रावर्तनात् यं यं काममधीते तं तमनेन साधयेत् अनेन गणपतिभिषिञ्चति स वाग्मी भवति। चतुर्थ्यामस्नं जपति स विद्यावान् भवति स यशोवान् भवति इत्यथर्वणवाक्यं। ब्रह्माद्यावरणं विद्यात् न बिभेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण जयति स वाञ्छितफलमवाप्नोति यः साज्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् साम्यग्राहीत्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद्भवति स सर्वविद्भवति य एवं वेद इत्युपनिषत्। शान्तिमन्त्रः ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। श्रीगणेशदुर्गैस्तोत्रम्। श्रीकृष्ण उवाच वद शिवमहानाथ पार्वतीरमणेश्वर दैत्यसङ्ग्रामवेलायां स्मरणीयं किमीश्वर। ईश्वर उवाच शृणु कृष्ण प्रवक्ष्यामि गुह्याद् गुह्यतरं महत् गणेशदुर्गदिव्यं च शृणु वक्ष्यामि भक्तितः त्रिपुरवधवेलायां स्मरणीयं कमीश्वर। दिव्यदुर्गप्रसादेन त्रिपुराणां वधः कृतः। श्रीकृष्ण उवाच हे रम्भस्य दुर्गमिदं वदत्वं भक्तवत्सल। ईश्वर उवाच शृणुवत्स प्रवक्ष्यामि दुर्गं वैनायकं शुभं संग्रामे च श्मशाने च अरण्ये चोरसङ्कटे नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात्
प्राच्यां रक्षतु हेरम्बः आग्नेयामग्नितेजसा यां यां लम्बोदरो रक्षेत् नैऋत्यां पार्वतीसुतः प्रतीच्यां वक्रतुण्डश्च वायव्यां वरदप्रभुः गणेशः पातु औदिच्याम् ईशान्यामीश्वरस्तथा ऊर्ध्वं रक्षेद्धूम्रवर्णो ह्यधस्तात्पापनाशनः एवं 10 दिशो रक्षेत् हेरम्बो विघ्ननाशनः हेरम्बस्य दुर्गमिदं त्रिकालं यः पठेन्नरः कोटिजन्मकृतं पापम् एकावृत्तेन नश्यति गणेशाङ्गारशेषेण दिव्यदुर्गेण मन्त्रितं ललाटं चर्चितं येन त्रैलोक्यवशमानयेत् मात्रागमसहस्राणि सुरापानशतानि च तत्क्षणात्तानि नश्यन्ति गणेशतीर्थवन्दनात् नैवेद्यं वक्रतुण्डस्य नरो भुङ्क्ते तु भक्तितः राज्यदानसहस्राणि तेषां फलमवापुनुयात् कदाचित् पठ्यते भक्त्या हेरम्बस्य प्रसादतः शाकनीडाकनीभूतप्रेतवेतालराक्षसाः ब्रह्मराक्षसकूष्माण्डाः प्रणश्यन्ति च दूरतः भूर्जे वा ताडपत्रे वा दुर्गं हेरम्बमालिखेत् करमूले धृतं येन करस्थाः सर्वसिद्धयः एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथिव्यदानि शतानि च गजदानसहस्रं च गणेशस्तवनात् फलं गजदानसहस्रं च गणेशस्तवनात् फलम् गणेशदिव्यदुर्गस्तोत्रम संपूर्णम। इसी प्रकार के वीडियो देखने के लिए चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। मिलते हैं अगले वीडियो में। हर हर महादेव। श्री गणपति मंगलमालिका स्तोत्रम। श्रीकंठ प्रेमपुत्राय गौरी वामांगवासिने द्वात्रिंशद्रूपयुक्ताय श्रीगणेशाय मंगलम्। आदिपूज्याय देवाय दन्तमोदकधारिणे वल्लभाप्राणकान्ताय श्रीगणेशाय मंगलम्। लंबोदराय शान्ताय चन्द्रगर्वापहारिणे गजाननाय प्रभवे श्रीगणेशाय मंगलम्। पंचहस्ताय वन्द्याय पाशाङ्कुशधराय च श्रीमते गजकर्णाय श्रीगणेशाय मंगलम्। द्वैमातुराय बालाय हेरम्बाय महात्मने विकटायाखुवाहाय श्रीगणेशाय मंगलम्। प्रश्नशृङ्गायाजिताय क्षिप्राभीष्टार्थदायिने सिद्धिबुद्धिप्रमोदाय श्रीगणेशाय मंगलम्। विलम्बियज्ञसूत्राय सर्वविघ्ननिवारिणे दूर्वादलसुपूज्याय श्रीगणेशाय मंगलम्। महाकायाय भीमाय महासेनाग्रजन्मने त्रिपुरारीवरोधात्रे श्रीगणेशाय मंगलम्। सिन्दूररम्यवर्णाय नागबद्धोदराय च आमोदाय प्रमोदाय श्रीगणेशाय मंगलम्। विघ्नकर्त्रे दुर्मुखाय विघ्नहर्त्रे शिवात्मने सुमुखायैकदन्ताय श्रीगणेशाय मंगलम्। समस्तगणनाथाय विष्णवे धूमकेतवे त्रयक्षाय भालचन्द्राय श्रीगणेशाय मंगलम्। चतुर्थीशाय मान्याय सर्वविद्याप्रदायिने वक्रतुण्डाय कुब्जाय श्रीगणेशाय मंगलम्। तुण्डिने कपिलाक्षाय श्रेष्ठाय ऋणहारिणे उद्दण्डोद्दण्डरूपाय श्रीगणेशाय मंगलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने विनायकाय विभवे श्रीगणेशाय मंगलम्। सच्चिदानन्दरूपाय निर्गुणाय गुणात्मने वटवे लोकगुरवे श्रीगणेशाय मंगलम्। श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च श्रीराजराजसेव्याय श्रीगणेशाय मंगलम्।
श्रीचामुण्डा कृपापात्र श्रीकृष्णेन्द्रविनिर्मितां विभूतिमातृकारम्यां कल्याण्यैश्वर्यदायिनीं श्रीमहागणनाथस्य शुभां मङ्गलमालिकां यः पठेत् सततं वाणीं लक्ष्मीं सिद्धिमवाप्नुयात्। यः पठेत् सततं वाणीं लक्ष्मीं सिद्धिमवाप्नुयात्। श्रीगणपतिमङ्गलमालिका स्तोत्रं सम्पूर्णम्। श्रीगणपत्यथर्वशीर्षं हरिः ओं। नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात अवोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरों। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तव मनुष्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निचृद्गायत्री छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। फलश्रुतिः एतदथर्वशीर्षं योधीते स ब्रह्मभूयाय कल्पते स सर्वतः सुखमेधते स सर्वविघ्नैर्न बाध्यते स पञ्चमहापापात् प्रमुच्यते। सायमधीयानो दिवसकृतं पापमनाशयति प्रातर्धीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्राधीयानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति
इदम् अथर्वशीर्षमशिष्याय न देयं यो यदि मोहाद्दास्यति स पापीयान् भवति। सहस्रावर्तनात् यं यं काममधीते तं तमनेन साधयेत्। अनेन गणपतिभिषिञ्चति स वाग्मी भवति। चतुर्थ्यामस्नं जपति स विद्यावान् भवति स यशोवान् भवति। इत्यथर्वणवाक्यं। ब्रह्माद्यावरणं विद्यात् न बिभेति कदाचनेति। यो दूर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति। यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति। यो मोदकसहस्रेण जयति स वाञ्छितफलमवाप्नोति। यः साज्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् साम्यग्राहीत्वा सूर्यवर्चस्वी भवति। सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते। स सर्वविद्भवति स सर्वविद्भवति। य एवं वेद इत्युपनिषत्। शान्तिमन्त्रः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। श्रीगणेशदुर्गैस्तोत्रम्। श्रीकृष्ण उवाच। वद शिवमहानाथ पार्वतीरमणेश्वर। दैत्यसङ्ग्रामवेलायां स्मरणीयं किमीश्वर। ईश्वर उवाच। शृणु कृष्ण प्रवक्ष्यामि गुह्याद्गुह्यतरं महत्। गणेशदुर्गदिव्यञ्च शृणु वक्ष्यामि भक्तितः। त्रिपुरवधवेलायां स्मरणीयं कमीश्वर। दिव्यदुर्गप्रसादेन त्रिपुराणां वधः कृतः। श्रीकृष्ण उवाच। हेरम्बस्य दुर्गमिदं वदत्वं भक्तवत्सल। ईश्वर उवाच। शृणुवत्स प्रवक्ष्यामि दुर्गं वैनायकं शुभं। संग्रामे च श्मशाने च अरण्ये चोरसङ्कटे। नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात्। प्राच्यां रक्षतु हेरम्बः आग्नेयामग्नितेजसा। यां यां लम्बोदरो रक्षेत् नैऋत्यां पार्वतीसुतः। प्रतीच्यां वक्रतुण्डश्च वायव्यां वरदप्रभुः। गणेशः पातु औदिच्याम् ईशान्यामीश्वरस्तथा। ऊर्ध्वं रक्षेद्धूम्रवर्णो ह्यधस्तात् पापनाशनः। एवं 10 दिशो रक्षेत् हेरम्बो विघ्ननाशनः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठेन्नरः। कोटिजन्मकृतं पापम् एकावृत्तेन नश्यति। गणेशाङ्गारशेषेण दिव्यदुर्गेण मन्त्रितं। ललाटं चर्चितं येन त्रैलोक्यवशमानयेत्। मात्रागमसहस्राणि सुरापानशतानि च तत्क्षणात्तानि नश्यन्ति गणेशतीर्थवन्दनात्। नैवेद्यं वक्रतुण्डस्य नरो भुङ्क्ते तु भक्तितः। राज्यदानसहस्राणि तेषां फलमवाप्नुयात्। कदाचित् पठ्यते भक्त्या हेरम्बस्य प्रसादतः। शाकनी डाकनी भूतप्रेतवेतालराक्षसाः। ब्रह्मराक्षसकूष्माण्डाः प्रणश्यन्ति च दूरतः। भूर्जे वा ताडपत्रे वा दुर्गं हेरम्बमालिखेत्। करमूले धृतं येन करस्थाः सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथिव्यदानि शतानि च। गजदानसहस्रं च गणेशस्तवनात् फलम्। गजदानसहस्रं च गणेशस्तवनात् फलम्। गणेश दिव्य दुर्ग स्तोत्रम संपूर्णम। इसी प्रकार के वीडियो देखने के लिए चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। मिलते हैं अगले वीडियो में। हर हर महादेव। श्री गणपति मंगलमालिका स्तोत्रम। श्रीकंठ प्रेमपुत्राय गौरी वामांगवासिने। द्वात्रिंशद्रूपयुक्ताय श्रीगणेशाय मंगलम्।
आदिपूज्याय देवाय दन्तमोदकधारिणे वल्लभाप्राणकान्ताय श्रीगणेशाय मङ्गलम्। लम्बोदराय शान्ताय चन्द्रगर्वापहारिणे गजाननाय प्रभवे श्रीगणेशाय मङ्गलम्। पञ्चहस्ताय वन्द्याय पाशाङ्कुशधराय च श्रीमते गजकर्णाय श्रीगणेशाय मङ्गलम्। द्वैमातुराय बालाय हेरम्बाय महात्मने विकटायाखुवाहाय श्रीगणेशाय मङ्गलम्। प्रश्निशृङ्गायाजिताय क्षिप्राभीष्टार्थदायिने सिद्धिबुद्धिप्रमोदाय श्रीगणेशाय मङ्गलम्। विलम्बियज्ञसूत्राय सर्वविघ्ननिवारिणे दूर्वादलसुपूज्याय श्रीगणेशाय मङ्गलम्। महाकायाय भीमाय महासेनाग्रजन्मने त्रिपुरारीवरोधात्रे श्रीगणेशाय मङ्गलम्। सिन्दूररम्यवर्णाय नागबद्धोदराय च आमोदाय प्रमोदाय श्रीगणेशाय मङ्गलम्। विघ्नकर्त्रे दुर्मुखाय विघ्नहर्त्रे शिवात्मने सुमुखायैकदन्ताय श्रीगणेशाय मङ्गलम्। समस्तगणनाथाय विष्णवे धूमकेतवे त्रयक्षाय भालचन्द्राय श्रीगणेशाय मङ्गलम्। चतुर्थीशाय मान्याय सर्वविद्याप्रदायिने वक्रतुण्डाय कुब्जाय श्रीगणेशाय मङ्गलम्। तुण्डिने कपिलाक्षाय श्रेष्ठाय ऋणहारिणे उद्दण्डोद्दण्डरूपाय श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने विनायकाय विभवे श्रीगणेशाय मङ्गलम्। सच्चिदानन्दरूपाय निर्गुणाय गुणात्मने वटवे लोकगुरवे श्रीगणेशाय मङ्गलम्। श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च श्रीराजराजसेव्याय श्रीगणेशाय मङ्गलम्। श्रीचामुण्डाकृपापात्र श्रीकृष्णेन्द्रविनिर्मितां विभूतिमातृकारम्यां कल्याण्यैश्वर्यदायिनीं श्रीमहागणनाथस्य शुभां मङ्गलमालिकां यः पठेत् सततं वाणीं लक्ष्मीं सिद्धिमवाप्नुयात्। यः पठेत् सततं वाणीं लक्ष्मीं सिद्धिमवाप्नुयात्। श्रीगणपतिमङ्गलमालिका स्तोत्रं सम्पूर्णम्।